आइए सुनते हैं श्री पितृगाथा स्तोत्रम। इमां च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदुसिंहस्य यमोघस्य तपस्विनः अपि न स्वकुले कचित् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि न सन्ततो जायेत् विष्णवालयविलेपनः समार्जनं वधर्मात्मा करिष्यते च भक्तितः अपि नः सन्ततौ जातो ध्वजं केशवमन्दिरे दास्यते देवदेवाय दीपं पुष्पानुलेपनः अपि न स्वकुले भूयात् एकादश्यां हि यो नरः करिष्यते उपवासं च सर्वपातकहानिलम् महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भवति वैष्णवासथ चेत्रकृत्। इमां च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदुसिंहस्य यमोघस्य तपस्विनः अपि न स्वकुले कचित् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि नः सन्ततो जायेत् विष्णवालयविलेपनः समार्जनं वधर्मात्मा करिष्यते च भक्तितः अपि नः सन्ततो जातो ध्वजं केशवमन्दिरे दास्यते देवदेवाय दीपं पुष्पानुलेपनः अपि न स्वकुले भूयात् एकादश्यां हि यो नरः करिष्यते उपवासं च सर्वपातकहानिलम् महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भवति वैष्णवासथ चेत्रकृत्। इमां च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदुसिंहस्य यमोघस्य तपस्विनः अपि न स्वकुले कचित् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि नः सन्ततो जायेत् विष्णवालयविलेपनः समार्जनं वधर्मात्मा करिष्यते च भक्तितः अपि नः सन्ततो जातो ध्वजं केशवमन्दिरे दास्यते देवदेवाय दीपं पुष्पानुलेपनः अपि न स्वकुले भूयात्
एकादश्यां हि यो नरः करिष्यते उपवासं च सर्वपातकहानिलम् महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भवति विष्णवासथ चेत्रकृत् इमां च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदुसिंहस्य यमोघस्य तपस्विनः अपि न स्वकुले कचित् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि नः सन्ततो जायेत् विष्णवालयविलेपनः समार्जनं वधर्मात्मा करिष्यते च भक्तितः अपि नः सन्ततो जातो ध्वजं केशवमन्दिरे दास्यते देवदेवाय दीपं पुष्पानुलेपनः अपि न स्वकुले भूयात् एकादश्यां हि यो नरः करिष्यते उपवासं च सर्वपातकहानिलम् महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भवति विष्णवासथ चेत्रकृत् इमां च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदुसिंहस्य यमोघस्य तपस्विनः अपि न स्वकुले कचित् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि नः सन्ततो जायेत् विष्णवालयविलेपनः समार्जनं वधर्मात्मा करिष्यते च भक्तितः अपि नः सन्ततो जातो ध्वजं केशवमन्दिरे दास्यते देवदेवाय दीपं पुष्पानुलेपनः अपि न स्वकुले भूयात् एकादश्यां हि यो नरः करिष्यते उपवासं च सर्वपातकहानिलम् महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भवति विष्णवासथ चेत्रकृत्।